स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः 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 मात्रा स्पर्शास्तु कौन्तेय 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 शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत आगमापायिनो नित्याः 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 तां स्थितिक्षस्व भारत मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत